ਵਾਹਿਗੁਰੂ ਸਾਧੂ। हरिः ॐ। सहस्रशिरसा पुरखः सहस्राख्यः सहस्रपात् सभोमिद्गुं सर्वं विस्पृतु वां चतुष्टदशाङ्गुलं मां पुरुष एवेदकुं सर्वं यदभूतं यत्सभाव्यम् उतामृतत्वाशेषानु यदन्येनातिरोहति। एतावानस्य महिमा तु ज्ञायां सपूरुषः पादोऽस्य अत्यादित्यपश्चाद्भूमिमथो पुरः तस्मादजना सर्वभूतञ्चः सामश्रियां शीतिं बाहुतिनुपादा उच्यते। ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ओरो तद्वैश्यः पदभ्याग् शूद्रो अजायतम्। चन्द्रमा मनसो जातः सूर्यो अजायत। श्रोत्रादवायुश्च प्राणश्च मुखादग्निरजायत। नाभ्या आसीदन्तरित्यग् ते स्नोभ्योः समवर्तत। तद्भ्यां भूमिर्धीशः श्रोत्रां तथा लोकाम् अकल्पयन्नं यदपुरुषं हविका वेदज्ञमन्नत। वसन्तोषासीदार्घ्यग्रीष्म इद्म शरद्धभिः सप्तशियासन्न परिधः सपितः सप्त समेधः कृतः। देवान अवध्नं पुरुषं वसुमं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नं देहनाकं महिमानहं सचन्द्रचत्र पूर्वे साध्यः पृथिवी शान्तिरापः शान्तिरोखदायाः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्ति।